好嘞。 वसुदे वसुतन्देवं कंसचाडूरमर्दनं देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः अर्जुन उवाच ज्यायसि कर्मणस्ते मता बुद्धिर्जनार्दन तत् किं कर्मणि घोरे जयसि केशव ्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि मे तदेकं वद निश्चित्य श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणाम नारम्भान्नैष्कर्म्य पुरुषोऽस्नुते न च संन्यसनादेवसिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्य तेवसकर्म सर्व प्रकृतिजर्गुण कर्मेन्द्रिया संयम य आते मनसनिियान्मूढ़ात् मिथ्याचार स उच्य यस्त्न्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्म ज्यायोह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येदकर्मणः यजाथाकणकोय कर्म बंधन तदर्थ कर्म कौंते युक्त सचर प्रजा सृष्ट्वा पुरोवाच प्रजापति प्रसविश्यम ईश वस्त देवान् भावयतानेन ते देवा भावयन्तु अह परस्परं भावयन्त श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञ भाविताः प्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्विषैः भुञ्जते ते त्वघम् पापा ये अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः भवति पर्जन्यो यज्ञः कर्म समुद्भवः विद्धि विद्धिब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्मनित्यं यज्ञे प्रतिष्ठितम् प्रवर्तितै चक्रन्नानुवर्तयति हयः अघायुरिन्द्रियारामोमोघम् पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न ना चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन्कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मि पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यै वर्त एव च कर्मणि यदि यञ्जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्तास्यामुपहन्यामि मा प्रजाः सक्ताः कर्मण्य कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथासक्तश्चिकरशुर्लोकसङ्ग्रहम् न बुद्धिभेदञ्जनयेद् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वानि उक्तः समाचरन् प्रकृतेः क्रियकमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्वभित्तुमहाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्वभिगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धिनष्टान् चेतसः सदृसञ्चेष्टते स्वस्याः प्रकृतेर्जानवानपि प्रकृतिं यान्ति भूतारिनिग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थेरागद्वेषोऽप्यवस्थितौ तयो नवसमागच्छेत्तौ ह्यस्य परिपन्थिनौ श्रेयान्स्वधर्मोभिगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरतिपूरुषः अनिच्छन्नपि वाष्णेयबलादिवनियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महासनो महापाप्मा विद्धेनमिह वैरिणम् धूमेनावृयते वह्निर्यथादर्शो मलेन च यथोल्बेनावृतो गर्वस्तथा तेनेदमावृतम् आवृतञ्जानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कान्तेय दुष्फुरेणा नलेन च इन्द्रियाणि एतैर्विमोहयत्ते एतैर्विमोहयत्तेषानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीह्येन जानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुम् महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगे संसच्चिदानन्दं वासुदेवं व्रजप्रियम् धर्मसंस्थापकं वीरं कृष्णो वन्दे जगद्गुरुं कृष्णो वन्दे जगद्गुरुं जय श्रीकृष्ण श्री गुरु चरण सरोज रज निज मुकुर सुधारी बर नौ जसु जो जसू फल कुबलचारी बुद्धिहीन तनु जानिके सुर पवन कुमार बुदि देहु मोहि हरहु कले सविकार जय हनुमान ज्ञान सागर जय कपि सती राम रामदूत अतुलित बल धामा अंजनी पुत्र पवन सुदनामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन बरन विराज सुबेसा कानन कुंडल कुञ्चित केसा हाथ वज्र औ ध्वजा विराजे कांधे मूज जने साजे शंकर सुवन केसरी नन्दन तेज प्रताप महाजगवन्दन विद्यावान गुनीयति चातुर राम काज करिवे को आतुर प्रभु चरित्र को रसिया राम लखन सीता सीतामनवसिया सूक्ष्मरूप धरि सि यहि दिखा विकट रूप धरि लंक जरावा भीम रूप धरि असुर संहारे रामचंद्र के काज समारे। लाय सजीवन लखन श्री रघुबीर हर शि लाए रघुपति की नी बहुत बड़ाई तुम मम प्रिय भरत सम भाई सहस बदन तुम रोजस गावे अस कही श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनि सा नारद सारद सहित आज... जम कुबेर दिख पाल कभी को विद कै सके तुम उपकार सुखी की कि ना राम मिलाय पद दीना तुम्हारो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानु ली लोताई मधुर फल जानू प्रभु मुद्रिका मेली मुख मानी जल दिलांगी गए अचरज नानी दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते राम दुआरे तुम रखारे बोतन आज्ञा बिनु पैसारे सब सुख तुम्हारी सरना तुम रक्षक काहू को डरना आपन तेज समारोह आपे तीनों लोक हाँकते कांपे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुना से रोग हरे सब पीरा हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जोलावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोर जो कोई लावे सोई अमित जीवन फल पावे जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदा रहो रघुपति के दासा भजन राम को पावे जन्म जन्म के दुख बिसरावे अंतकाल काल पर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल बीरा जय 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 हनुमान गोसाई कृपा कर गुरुदेव की नाई जो सत् पाठ कर कोई छूट बन्दी महा सुख होई जो यह पढ़े हनुमान चलीसा होय सिद्धि साखी गौरीसा तुलसीदास सदा चेरा की जय नाथ हृदय महडेरा पवन तनय संकट मंगल मूरति रूप रामलखन सीता सहित हृदय भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय